अथ प्रथमो अध्यायः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समावेतायुयुत्सवः माम का पाण्डवाश्चैव किम् अकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढम् दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैताम् पाण्डुपुत्राणाम् आचार्यमहतीम् च मुम् व्यूढाम् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमार्जुन समायुधि युयुद्धाणो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशिराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युद्धामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महार्थाः अस्माकम् तु विशिष्टाये तानि बोद्धद्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थम् ताम्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मन्दर्धेत्यप्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तम् तदस्माकम् बलम् भीष्माभिरक्षितम् पर्याप्तम् द्विदमेतेषाम् बलम् भीमाभिरक्षितम् अयान्येषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षम् कुरु वृद्धपितामहः सिंहनादम् विनद्योच्चैः शङ्खम् दध्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च कणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलो अभवत् ततः श्वेतैर्हयैर्युक्ते महन्ति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यम् हृषीकेशो देवदत्तम् धनञ्जयः पौण्ड्रम् दध्मौ महाशङ्खम् भीमकर्मावृकोदरः अनन्तविजयम् राजा कुन्ती पुत्रो युधिष्ठिरः नकुलसह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारब्धः दृष्टद्युम्नो विराटश्च सात्यकेश्चापराजितः
द्रुपदौ द्रौपदेयाश्च सर्वशं प्रतिदीपते सौबन्ध्रश्च महाबाहुः शङ्खान् दध्मो पृथक् पृथक् सघोषो धार्तराष्ट्रानाम् हृदयानि व्यदारयत् नभश्चन् पृथिवीम् चैव तुमुलो अभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशम् तदा वाक्यम् इदम् माह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथम् स्थापय मे अच्युत यावदेतान् निरीक्ष्यहम् योधुकामानवस्थितान् तैर्मया सह योधव्यम् अस्मिन् रणसमुद्यमे योच्यमानानवेक्ष्यहम् य एते अत्र समागताः भारतराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशो गुडाकेशेन भारतम् सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषाम् च महीचिताम् उवाच पार्थ पश्येतान् समवेतान् कुरुनिति तत्र पश्य स्थितान् पार्थः पितॄणथ पितामहान् आचार्यान् मातुलान् भ्रातृन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निदमम् ब्रवीत्